तुलसीविवाहविशेष तुलसीस्तोत्र जगद्धात्रे नमस्तुभ्यं विष्णोश्च प्रियवल्लवे यतो ब्रह्मादयो देवा सृष्टिश्चित्यन्तकारिणा नमःलसीकल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवि नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वपद्योऽपि सर्वदा कीर्तितापि स्मृता वापि मानवम् मामी शिरसा देवीं तुलसीनि विलसस्तू यं दृष्ट्वा पापि नो मत्यामुच्यन्ते सर्वकिल्बिषात् तुलस्यारक्षितं सर्वं जगदेतचराचरम् या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरे नमसतुलस्यातितरां यस्यै बुद्धाञ्जलिं कलो कलयन्ति सुखं सर्वं श्रियो परं तुलस्यानापरं किञ्चिद्दैवतमनं जगतीतले यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवा तुलसीपल्लवं विष्णव शिरस्यारोपितं कलौ आरोपयति सर्वाणि सीवरमस्तके। तुलसीं सकलादेवा वसन्ती सततं यतः हतस्तामर्चयल्लोके सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिके इति स्तोत्रं पुरागीतं पुण्डरीके नदीमता विष्णुमर्चयता नित्यं शोभनैस्तुलसीदलैः तुलसी श्रीर्महालक्ष्मीर्विद्याविद्या यशस्विनी धर्मा धर्मानना देवी देवी देवमना प्रिया लक्ष्मीप्रिया सखी देवी द्युर्भूमिरसलाचला षोडशतानि नामानि तुलसी कीर्तयन्नरा लभते विष्णु भक्तिमन्ते लवेत। लभेत् तुलसीवर्महालक्ष्मी पद्मिनी श्रीहरिप्रियां तुलसी श्रीसखीशुभे पापहारिणीपुण्यदे नमसे नारदनुते नारायणमनप्रियाये